श्री गणेशाय नमः। अथ श्री बुधस्तोत्रम् विनियोगः। अस्य श्री बुधस्तोत्र महामन्त्रस्य वसिष्ठ ऋषिः अनुष्टुप् छन्दः बुधो देवता बुधप्रीत्यर्थं जपे विनियोगः। भुजे चतुर्भिः वरदा भयासितगतम् वहन्तं सम्मुखं प्रशान्तं पीतप्रभं चन्द्रसुतं सुरेभ्यं सिंहे निष्णं बुधमाश्रयामि। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः। सिंहवाहं सिद्धनुतं सौम्यं सौम्यगुणान्वितं सौम्यसूनं सुराध्यक्षं सर्वदं सौम्यमाश्रये। बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये। आत्रेय गोत्र संजात माश्रितार्थ निवारणम् आदित्येय कुलाराध्यं सुसिद्धिमाश्रये। कलानिधि तनुजातं करुणारसवारिधिं कल्याणदायिनीं नित्यं कन्यारास्यधिपं भजे। मन्दस्मितमुखाम्भोजं मनमतायुतसुन्दरं मिथुनाधीशं नघं मृगाङ्गतनयं भजे। चतुर्भुजं चारुरूपं चराचरजगत्प्रभं चर्मं खड्गधरं वन्दे चन्द्रग्रहतनुभवम्। पञ्चास्य वाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधतनुं भजे। बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठे शृणुयावापि सर्वाभीष्टवाप्नुयात्। ॐ श्री गणेशाय नमः। अथ श्री बुधस्तोत्रम् विनियोगः। अस्य श्री बुधस्तोत्र महामन्त्रस्य वसिष्ठ ऋषिः अनुष्टुप् छन्दः बुधो देवता बुधप्रीत्यर्थं जपे विनियोगः। भुजे चतुर्भिः वरदा भयासितगतं वहन्तं सम्मुखं प्रशान्तं पीतप्रभं चन्द्रसुतं सुरेभ्यं सिंहे निष्णं बुधमाश्रयामि। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः। सिंहवाहं सिद्धनुतं सौम्यं सौम्यगुणान्वितं सौम्यसूनं सुराध्यक्षं सर्वदं सौम्यमाश्रये। बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये। आत्रेय गोत्र संजात माश्रितार्थ निवारणम् आदित्येय कुलाराध्यं सुसिद्धिमाश्रये। कलानिधि तनुजातं करुणारसवारिधिं कल्याणदायिनीं नित्यं कन्यारास्यधिपं भजे। मन्दस्मितमुखाम्भोजं मनमतायुतसुन्दरं मिथुनाधीशं नघं मृगाङ्गतनयं भजे। चतुर्भुजं चारुरूपं चराचरजगत्प्रभं चर्मं खड्गधरं वन्दे चन्द्रग्रहतनुभवम्। पञ्चास्य वाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधतनुं भजे।
बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठे शृणुयावापि सर्वाभीष्टवाप्नुयात्। ओम श्री गणेशाय नमः। अथ श्री बुधस्तोत्रम् विनियोगः। अस्य श्री बुधस्तोत्र महामन्त्रस्य वसिष्ठ ऋषिः अनुष्टुप् छन्दः बुधो देवता बुधप्रीत्यर्थं जपे विनियोगः। भुजे चतुर्भिः वरदा भयासितगतं वहन्तं सम्मुखं प्रशान्तं पीतप्रभं चन्द्रसुतं सुरेढ्यं सिंहे निष्णं बुधमाश्रयामि। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः। सिंहवाहं सिद्धनुतं सौम्यं सौम्यगुणान्वितं सौम्यसूनं सुराधक्षं सर्वदं सौम्यमाश्रये। बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये। आत्रेय गोत्र संजात माश्रितार्थ निवारणम् आदित्येय कुलाराध्यम् सुसिद्धिमाश्रये। कलानिधि तनुजातम् करुणारसवारिधिम् कल्याणदायिनीं नित्यम् कन्यारास्यधिपं भजे। मन्दस्मितमुखाम्भोजम् मनमतायुतसुन्दरं मिथुनाधीशं नघं मृगाङ्गतनयं भजे। चतुर्भुजं चारुरूपं चराचरजगत्प्रभं चर्मं खड्गधरं वन्दे चन्द्रग्रहतनुभवम्। पञ्चास्य वाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधतनुं भजे। बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठे शृणुयावापि सर्वाभीष्टवाप्नुयात्। ओम श्री गणेशाय नमः। अथ श्री बुधस्तोत्रम् विनियोगः। अस्य श्री बुधस्तोत्र महामन्त्रस्य वसिष्ठ ऋषिः अनुष्टुप् छन्दः बुधो देवता बुधप्रीत्यर्थं जपे विनियोगः। भुजे चतुर्भिः वरदा भयासितगतं वहन्तं सम्मुखं प्रशान्तं पीतप्रभं चन्द्रसुतं सुरेढ्यं सिंहे निष्णं बुधमाश्रयामि। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः। सिंहवाहं सिद्धनुतं सौम्यं सौम्यगुणान्वितं सौम्यसूनं सुराधक्षं सर्वदं सौम्यमाश्रये। बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये। आत्रेय गोत्र संजात माश्रितार्थ निवारणम् आदित्येय कुलाराध्यम् सुसिद्धिमाश्रये। कलानिधि तनुजातम् करुणारसवारिधिम् कल्याणदायिनीं नित्यम् कन्यारास्यधिपं भजे। मन्दस्मितमुखाम्भोजम् मनमतायुतसुन्दरं मिथुनाधीशं नघं मृगाङ्गतनयं भजे। चतुर्भुजं चारुरूपं चराचरजगत्प्रभं चर्मं खड्गधरं वन्दे चन्द्रग्रहतनुभवम्।
पञ्चास्य वाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधतनुं भजे बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठे शृणुयावापि सर्वाभीष्टवाप्नुयात्